ॐ महो वर्णः सरस्वती प्रचेदयति केतुना धियो विश्वा विराजति। अस्य विश्ववैदिक विज्ञान सम्मेलनस्य सूत्रधाराः सम्मान्याः श्रोत्रिय ब्रह्मनिष्ठाः श्री रानी सदाशिवमूर्तिमहोदयाः, येषाम् आध्यक्षे इदं सर्वं प्रचलति। प्राच्य अर्वाच्य ज्ञान विज्ञान विशारदाः सम्मान्य सुब्रह्मण्य महोदयाः, सम्मान्यः घनपाठी महोदयाः, अन्ये वैदिक विद्वांसः, प्रियांसः, छात्राश्च। अद्य महत्सौभाग्यं वयं वैदिक विज्ञान विषये किमपि अत्र चर्चयामः। अहं वेदे योग विज्ञानम् अमुं विषयम् आश्रित्य किञ्चित् विवक्ष्योरुपस्थितोऽस्मि। परमात्मना सर्गादौ सकलमनुष्याणां पुरुषार्थचतुष्टयसिद्धये ऋषीणां सदयहृदये प्रकटितः वेदाः सर्वज्ञानविज्ञानमयाः इति शास्त्रसमयः। अध्यात्मविद्या विद्यानाम् इति विद्यासु अध्यात्मविद्या श्रेष्ठा। एषैव पराविद्या तदक्षराधिगमक्षमत्वात् मुमुक्षुभिरवश्यम् अधिगन्तव्या। सर्वासु विद्यासु योगविद्यायाः श्रेष्ठत्वं प्रतिपादयता उक्तं सर्वशास्त्रेषु योग एव सारभूत इति। प्रमथ्य चतुरो वेदान् सर्वशास्त्राण चैव हि सारन्तु योगिभिः पीतं तक्रं पिबन्ति पंडिताः। तो वयं तक्रपायिनः न भवेम, वयं सारवद्ग्रहीतार भवेम इति योगविद्या अवश्यमेव अस्माभिः उपासनीया। यद्यपि योगशब्दस्य अनेकार्थाः जीव परमात्मनः संयोग प्राणापानयोः संयोग इत्यादयः विद्यन्ते, तथापि योगशास्त्रे समाधिरर्थ एवाभीष्टः। समाधिस्वरूपं विवृण्वन् योगशास्त्रे उक्तं तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः। अमुमेव भावं द्योतयता ऋचि आम्नातं यदग्नेस्याम् अहं त्वं त्वं बाघास्य अहं स्युष्टे सत्या इहाशिष इति। हे सर्वप्रकाशक परमात्मन्, यदा साधनेन आवयोर अभेदः स्यात् तदा ते शुभाशिषः सत्या सफला स्युः। अमुं भावम् उपनिषत्स्वपि आत्मद्रष्टारो ऋषयो विविधरूपेण वर्णयामासु। यदात्मतत्त्वेन तु ब्रह्मतत्त्वं दीपोपमेन युक्तप्रपश्येत् अजं ध्रुवं सर्वतत्त्वैर्विशुद्धं ज्ञात्वा देवं मुच्यते सर्वपापे इत्यादि। यजुर्वेदे परमात्मनः प्राप्तये धीमनसो परमात्मनि योजनेन परेशस्य परिस्तुतिः संभवति इति वर्ण्यते। युञ्जते मन ऊत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चितः विहोत्रा तदेव युना विदेक इन्महि देवस्य सवितुः परिस्तुति। तं स परमात्मानं समाधिहेतुः बाजेभिः सकलधनबला सामर्थ्यैः अभिमुखी स्यात्। ततो योगयुक्तानां योगिनां सेवायै अणिमादिसिद्धिनिकराः प्रतिफलम् आज्ञाम् आतिष्ठन्ते। यदा तु स्वरूपावस्थितिर्भवति तदा जीवः क्लेशपाशान् विमुच्य परमानन्दसागरे निमज्जमानो विहरति। न केवलम् आत्मदर्शनमेव अपितु योगं विना विपश्चितां यज्ञादि श्रेष्ठकर्माणि अपि न सिद्ध्यन्ति। यथा यज्ञादि श्रेष्ठकर्माण्यपि न सिद्ध्यन्ति। योगस्य एतन् महत्त्वम् अभिलक्ष्य योगी याज्ञवल्क्यो लिलेख इज्याचार दमाहिंसा दान स्वाध्याय कर्मणाम् अयं तु परमो धर्म यत् योगेन आत्मदर्शनम्। अस्य योगस्य सिद्ध्यर्थं परमात्मनः प्रार्थना परमासाहिका विद्यते। साधकः सर्वेषु योगेषु संग्रामेषु च परमैश्वर्यम् ऐश्वर्यवन्तम् इन्द्रं प्रार्थयन्ते तथा तेषां रक्षा भवति। योगे योगे तवस्तरं बाजे बाजे हवामहे सखायम् इन्द्रमूतये। एवं परमात्मनः सम्यक् दर्शनाय अनेके उपायाः वेदेषु वर्णिता। एवं तत्त्वदर्शनोपाय एव योग उच्यते। आधुनिकं विज्ञानं नाम किमपि कष्टं कामपि समस्यां वा निवारयति। योगस्तु समस्त दुःखानां प्रशमनोपायः। वैदिक साहित्ये योगांगानां स्फुटं वर्णनम् उपलभ्यते। तत्र अहिंसादि यमा यथा। अहिंसा अनेक वेदमन्त्रेषु द्विपदां चतुष्पदां हिंसा प्रतिसिद्धा। सर्वेषु प्राणिषु च मित्रदृष्ट्या व्यवहार आदिष्ट। दिग्मान्त्रं यथा मा हिंसेहि पुरुषं जगत्
मां मा हिंसि पुरुषं जगत् इमं मा हिंसि अदितिं पशुं यदि नो गां हंसि यद्यस्वं यदि पूरुषं तन्त्वा सीसेन विद्यामो यथा नो असग अवीरः पुमान् पुमांसं परिपातु विश्वतः धृते दिग्वं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्तां मित्रस्य अहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे इत्यादिकं। वैदिकी हिंसा हिंसा न भवति इत्यादि आभणकन्तु राजनीति दण्डनीत्यादि क्षेत्रे औचित्यम् आवहति। पशुयागवादीनां मतानि तु अध्वर शब्दस्य निरुक्तकृता निर्वचनम् एव खण्डयति। अध्वर इति यज्ञ नाम ध्वरति हिंसाकर्म तत्प्रतिषेधः। हिंसा विषये कथं हिंसाया के अस्माकं शरीरे दुर्भावः रोगः उत्पद्यन्ते तत्तु अस्माकं श्रुतिसाहित्ये वर्णितमेव। तत्र मदन मोहन बजाज महोदय दिल्ली विश्वविद्यालयस्य फिजिक्स विभागे प्राध्यापकः अस्ति। तेन कामधेनु विश्वविद्यालयः तत्र सञ्चाल्यते। यदि गवां हिंसा भवति तो गोहिंसया बध्यमान पशूनां कारुणिकचित्कारजन्य यः संवेगः वर्तते तेषां तरङ्गैः तावती शक्तिः सञ्जायते येन भूकम्पादि अपि सम्भवति। तस्य पुस्तकमस्ति इटियोलॉजी ऑफ अर्थक्वेक्स क्लासिक्स एंड क्वांटम अप्रोच ऑफ डिस इफेक्ट इत्यादि पुस्तकानि लेखाः तेन संलिखितानि सन्ति। तत्र एतत् सर्वं सविस्तरं द्रष्टुं शक्यते। योगसूत्रे अहिंसा प्रतिष्ठायां योगिनः सान्निध्ये वैरत्यागः निर्दिष्ट। एतत् सुविदितमेव यत् अस्माकं हृदयभावः मित्रत्वादिदृष्टिर्वा सर्वमपि जगत् प्रभावयति। योगस्य प्रथमाङ्गीभूतस्य आद्योपाङ्गरूपा अहिंसा एव अद्यतनीयं वैश्विकं समग्रं हिंसा युद्धादि वातावरणं प्रशमयितुम् अलम्। वेदेषु सत्यस्य वर्णनं विशदतया दृश्यते। यज्ञदीक्षायां यजमानः आदावेव संकल्पयति अग्ने व्रतपते व्रतं चरिष्यामि तच्छकेयं तन्मे राध्यताम् इदमहम् अनृतात् सत्यमुपेमि इत्यादि। सत्यं च मे श्रद्धां च मे यज्ञेन कल्पताम् ऊर्क् च मे शृणृता च मे यज्ञेन कल्पताम् सा मा सत्युक्तिः परिपातु विश्वतः इत्यादि। तत्र पृथिवीसूक्ते सत्यं बृहत् ऋतमुग्रं दीक्षा तपो ब्रह्म यज्ञः पृथिवीं धारयन्ति। अथर्वणि पृथिव्याः धारकगुणेषु सत्यस्यैव आद्यं स्थानं। सत्यस्य महत्त्वं विवृणवता शास्त्रान्तरेऽपि उक्तं नहि सत्यात् परो धर्म। सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वं योगिनश्च वाक् अमोघा भवति इति ब्राह्मणोपनिषत् साहित्ये भूयांसि प्रमाणानि अमुं तथ्यं प्रमाणयन्ति। भवभूतिरपि अत्राह ऋषीणां पुनराद्यानां वाचम् अर्थो अनुधावति। सत्यनिष्ठस्य सत्यप्रतिष्ठाजन्यं फलमपि संकल्पशक्तिरेव उदेति। येषां वाङ्मनसि यथार्थविषयक भवतः तेषाम् इच्छाशक्तिरमोघा भवति। यथा सम्मोहनादेशेन हिप्नोटिक सजेशन रोगः मिथ्यात्ववादित्व भिरुतादिभावः अवगच्छन्ति तथैव सत्यनिष्ठ योगिनः संकल्पशक्त्या इच्छाप्रवाहेण धार्मिको भव भूयः इति धार्मिको भवति। एते योगिनः स्वस्वामर्थ्यात् भिन्नं व्यर्थं संकल्पं कदापि न कुर्वन्ति जलं विद्भव इत्यादि रूपम्। उपनिषत्सु योगिनः संकल्पशक्तेः प्रभावः सविस्तरं प्रभावः वर्णितः। एतथा यं यं लोकान् संकल्पयन्ति याश्च कामान् कामयते तत्सर्वं तस्य संकल्पात् एव उपतिष्ठते इत्यादिकम्। तत्र अस्ते विषये वैदिक साहित्ये निर्देशो प्राप्यते। मा गृहः कस्यचित् वनं ऋग्वेदः आम्नाति यत् स्तेनाः दण्डनीयाः प्रजाश्च स्ते कर्मणो निवारणीयः। चोराणां पापानां वा अस्माकम् उपरि प्रभुता न स्यात्। इमे स्तेनाः दण्डनीयाः वर्जनीयाश्च सन्ति बन्धनीयाश्च नेत्वा स्तेनं यथा रिपुं तपादि इत्यादि। हिंसा सत्य अस्त्यादि यमविरुद्धकर्मभिः कर्तु मनोमय कोश शरीरस्य विविध ग्लैंड्स सन्ति स्राविग्रन्थयः ते दुष्प्रापिताः भवन्ति। तेभ्यश्च अनेक रोगाः आयुषः क्षीणता च जायते विसरसाश्च निर्गच्छन्ति। अतस्मात् हृदि निधाय एव आयुर्वेदीय आचार रसायन अध्याये धार्मिकः दाता सत्यवादी असूयकः 100 वर्षाणि जीवति इत्यादिकं रसायन अध्याये सविस्तरं प्रतिपादितम्।
उपासितारं वृद्धानाम् आस्तिकानां जितात्मनां धर्मशास्त्रं परं विद्या नरं नित्य समाहितं केनापि असत्कर्मणि अस्माकं मनोमयकोशः दुष्प्रभावितः भवति। मनसि दुष्प्रभाविते तेन अस्माकं प्राणमयकोशः विकृतिमेति। विकृत प्राणमय संस्थानेन विविध रोगान् प्राणसंस्थानं जनयति। एतत् अस्य विज्ञानं वर्तते। यथा क्रोधेन अस्माकं एड्रिनलाइन, कोर्टिसोल, तनाव हार्मोन्स, टेंशन हार्मोन एते उत्पादयन्ति। तच्च हृदयगतिं रक्तचापं तेन वर्धते। सतत क्रोधहिंसया शिरोर्ति, उदररोगः, अनिद्रा, चिंता, अवसाद, उच्च रक्तचाप, हृदयघातादि अनेक रोगाः जायन्ते। तद्दूरीकरणाय तत्रैव योगशास्त्रे निर्दिष्टं वितर्क भावने प्रतिपक्ष भावनमिति। वितर्क हिंसादयो कृतकारिता अनुमोदिता तेहाद परिताप इति प्रतिपक्ष भावनम् इत्यादि। यम विरुद्ध हिंसा असत्य स्तेय कर्मणाम् आचरणात् धर्मशास्त्रेषु विविध रोगाणाम् उत्पत्तिर्वर्णिता। यथा गुरुतल्पगामी भवेत् मेहि इत्यादि। पुराणेषु च केन केन पापेन के रोगाः जायन्ते एतत् सविस्तरं प्रतिपादितं। कथमेतत् चेत् यदा कश्चित् किमपि दुष्कर्म आचरति तदा अन्तर्यामिनः या अन्तर्यमन व्यवस्था वर्तते तत् सतत कार्यशीला वर्तते एव। चौर्य हिंसादि कर्मसु अस्माकं मनसि या विकलता जायते, टेंशन जायते, तेन अनेके रोगाः जायन्ते। श्रुति प्रतिपादयति दृष्ट्वा रूपे व्याकरोत् सत्यानृतेः प्रजापति अश्रद्धाम् अनृते दधात् सत्यागम सत्ये प्रजापति इत्यादि। क्षणं कल्पयन्तु तावत् यदि कस्मिंश्चित् भये समुपस्थिते, केनापि भयजन्य कारणे उपस्थिते किं भवति? सर्वदा अस्माकं यत् नाभिमण्डलं भवति तत् संकुचितं भवति। नाभिमण्डले संकुचिते सति तत्र यः समानप्राणोर्जा वर्तते सा क्षीयते। सततं तेषु कारणेषु उपस्थितेषु नाभिमण्डलस्थ समानप्राण विकृतिमेति तेन पाचतंत्र सम्बद्धा अनेके असाध्या आमयाः प्रादुर्भवन्ति। एतत् रहस्यं स्वस्थ शब्दोपि विवृणोति। तत्र समानवायोः कार्यव्यवस्था वर्तन्ते। समानवायौ तत्र अस्माकम् आमाशय तिष्ठति, यकृत्, अग्नाशय, लघु अन्तरेषु रसक्षरणं, भोजने तन्मिश्रणं, यथास्थानं रसप्रापणं, मस्तिष्कस्य पुष्टिकरणं, मूत्रादिस्थानस्य सहयोगः, एतत् समानप्राणस्य कार्यः वर्तन्ते। यदि भयादि हिंसादि कारणजन्येन अस्माकं नाभिमण्डलं संकुचिताम् एति तर्हि समानवायो क्षीणे सति एते रोगाः एतत् सम्बन्धाः रोगाः निश्चितमेव प्रादुर्भविष्यन्ति। अतएव एतत् यत् हिंसादि परिवर्ज्यते, यमादिषु अहिंसा इत्यादि व्यवस्था वर्तते, तत्सर्वं नूनमेव योगमार्गे अस्माकं लाभकरं भवति। अत्र अन्यच्च स्वस्थ शब्द स्वस्मिन् स्थितः स्वरूपे स्थितः इत्येति तदा द्रष्टुः स्वरूपे अवस्थानं। यदा यावत्पर्यन्तं कश्चित् योगस्थ न भवति तावत्पर्यन्तं सम्पूर्णतया कश्चित् स्वस्थतां प्राप्तुं न शक्नोति। यतः अस्माकं स्वस्थे सति, स्वस्थे इत्युक्ते आत्मस्थे सति एव ये समदोषा समग्निश्च समधातु मलक्रिया इति स्वास्थ्यस्य लक्षणं वर्तते। दोषाणां साम्यस्थितिर्भवति। यदि मन्यतां कस्मिंश्चित् रजोगुणे प्रवृद्धे सति तो रजोगुणे प्रवृद्धे अस्माकं या इच्छा रजोगुणसम्बद्ध इच्छा सन्ति, प्रवृत्तयः सन्ति, तासां प्रवृत्तीनाम् उदयः भविष्यति। तेन तादृशैरस्माकं कर्मप्रवृत्तिर्भविष्यति। रजोगुणकर्मभिश्च अनेके पित्तवातादि दोषाणां वृद्धिर्भविष्यति। तेन तज्जन्यः अनेके रोगाः भविष्यन्ति। एतत् सर्वम् एतदस्य वैज्ञानिकं रहस्यं वर्तते। अन्यच्च अस्तेय प्रतिष्ठायां साधकस्य अस्तेय प्रतिष्ठायां सर्वत्रोपस्थानं आदिकं यद्भणितं तत्सर्वं वयं प्रत्यक्षं पश्यामः। अत्र अद्यत्वे अस्माकं ये सिद्धाः सन्ताः साधवः सन्ति तेषां पार्श्वे सर्वविधानां रत्नानाम् उपस्थितिर्स्वतः एव जायते। तेषां मुखमण्डले या प्रतिभा भवति, यत् आभामण्डलं भवति, तेन आकृष्टः भावुकः भक्तः
सर्वविधं रत्नं सर्वतो प्रयच्छन्ति इति सर्वं वयं साक्षात् पश्यामः एव। ब्रह्मचर्य विषये उपस्थेन्द्रिय संयम अन्य वीरलाभेन शब्दब्रह्मणि परब्रह्मणि च गतिः ब्रह्मचर्यम् उच्यते। अथर्ववेदस्य एकादश मंडलस्थ पंचमे सूक्ते शवीशदं ब्रह्मचर्य महत्वं प्रतिपादितं। ब्रह्मचर्येण राजा राष्ट्रं विरक्षति, आचार्यो ब्रह्मचारिणं ब्रह्मचर्य बलेन पालयति शिक्षयति च। इंद्रः जीवात्मा ब्रह्मचर्य बलेन स्वेन्द्रियाणि बलवन्ति चिरं यावत् सुखयुक्तानि च सम्पादयति। विद्वांसः देवाः ब्रह्मचर्येण मृत्युमपि अपहत्य चिरायुषो भवन्ति। ब्रह्मचारी तपसा श्रमेण यज्ञ कर्मभिश्च त्रीन् लोकान् पिबर्ति। ब्रह्मचर्येण देवा तपसा मृत्युम् उपाघ्नत इत्यादि। अपरिग्रह अपरिग्रह विषय ईशोपनिषदः प्रथम एव मंत्र त्यागभाविन जगत् भोगानि भोक्तव्यानि अन्यच्च वित्तगर्ह परिहार्य इति विशदयति। अनेन जन्मकथन्ता संबोध जायते। अपरिग्रहेण शरीर भोग्य विषये तुच्छता ज्ञानेन शरीरमपि परिग्रह रूपम एव अनुभूयते। अतएव विषय शरीराभ्यां मनः पृथकत्वं मनसः पृथकत्वम् अनुभूयते। अस्य पृथकत्व ध्यानेन जन्मकथन्ता संबुध्यते। एतदुक्तं भवति शरीर विषयाभ्यां सह घनिष्ठताजन्यो मोह एव पूर्वपरज्ञान प्रतिबंधकः तन्नासे पूर्वापरज्ञानम् उदेति। शौच संतोषादि नियमानामपि वेदेषु साक्षात् परोक्षतया वा विशदं वर्णनं प्राप्यते। तत्र ब्रह्मचर्य विषये धन्वन्तरि कथयति मृधो व्याधि जरानासि पीयूषं परमौषधं ब्रह्मचर्यं महत्रत्नं सत्यमयं वदाम्यहम्। एतत् ब्रह्मचर्य विषये सविशदं ब्रह्मचर्य सूक्तेपि बहु विस्तरेण प्रतिपादितं। किंचित प्राणायाम विषय उच्यते। अस्मिन् प्राणशक्तेः महत्व विषये वेदेषु सुसूक्ष्मं रहस्यम् अवाप्यते। आसन सिद्धे श्वास प्रश्वासोर् गतिविच्छेदः प्राणायाम इति सर्वं वयं विद्मः एव। अनेन प्राणायामेर अनेके असाध्य रोगाः अपि निवर्तन्ते। धारणासु च मनसः योग्यता वर्धति। कर्म एव अज्ञानस्य जीवनवृत्तिः कर्म एव अज्ञानस्य जीवनवृत्तिः। अतः कर्मणि क्षीणे अज्ञानमपि क्षीयते। यतः शरीरेन्द्रियाणां निष्कर्मता आपाद्यते प्राणायामेन तत्संस्कारेण साधारण क्लिष्ट कर्म संस्काराः अपि क्षीयन्ते। प्राणशब्दस्य विषये बहुत सविस्तरं वर्णनं प्राप्यते। प्राणो विराट प्राणो दृष्टि प्राणं सर्वम् उपासते। प्राणो हि भूतं भव्यं प्राणे सर्वं प्रतिष्ठितं। प्राणेष्वेव अर्कः प्राणः प्रजापति अमृतं प्रज्ञात्मा सूर्यः सप्त ऋषयः सप्त प्राणाश्च सन्ति। प्रश्नोपनिषदि छान्दोग्ये कौशतिकोपनिषदे आरण्यक साहित्ये च अस्य महत्त्वं ऋषयो वर्णयमासु। स एव प्राण देवकोशस्य अन्तस्य मनसः रक्षिता वर्तते। ऐतरेयारण्यके प्राणोपासना विस्तरणेन प्रतिपादिता। यथा सोऽयम् आकाशः प्राणेन बृहत्या विष्टब्धः तत् यथा अयम् आकाशः प्राणेन विहत्या विष्टब्धः एवं सर्वाणि भूतानि आपिपीलिकाभ्य प्राणेन विष्टब्धानि इत्ययं विद्यात्। सर्वा ऋचः सर्वे वेदाः सर्वे घोषाः एकैव व्याहृते प्राण एव प्राणऋच इत्येवं विद्यात्। एवं यः प्राणस्वरूपं विचिन्त्य प्राणम् उपासते स तादृशं फलं लभते। अनेन प्राणचिकित्सा दैवीचिकित्सा उच्यते। अनेन असाध्यतमा रोगाः अपि निवर्तन्ते। अस्माकं हरिद्वारस्थ स्वामी रामदेव महोदय अनेकान् असाध्यान् रोगान् ये अद्यत्वे आधुनिकचिकित्सा पद्धत्याः असाध्यतमाः सन्ति ते रोगाः अपि प्राणायामेन निवर्तन्ते। तत् अस्मिन् विषये न बहु वक्तव्यं। प्राणायाम कोशसाधना विषये वर्तते। किञ्चित् अत्र एतत् उक्त्वा अहं विरमामि। प्राणोपासनया उत्तम स्तोत्रादिभ्यश्च परमात्मा उपासकस्य सर्वविधं सहायं करोति। वित्ररूप पापेभ्यः आत्मनः रक्षा वर्तते। यथा वयं विद्मः मरुतः आत्मनः सेना वर्तन्ते। प्राणायामोपासना योगिनः नक्षत्राणि इव प्रकाशन्ते। अर्चन्ते अर्कं मरुतः स्वर्गाः अस्ताम् एति श्रुतो भुवः स युवा स इन्द्रः वातजुतो अभियो अभिरक्षति त्वना प्रजः पिपर्ति बहुधा विराजति। तपश्रिये मरुतो मर्जयन्तो यत्ते जनिम चारुचित्रम् इत्यादि मंत्रैः एतत् प्राणोपासनायाः प्राणमयकोशस्य साधना कथं कर्तव्या एतत् अत्र संकीर्त्यते। नमोऽस्त्वस्तायते नमोऽस्तु परायते नमस्ते प्राणतिष्ठते आसीनाय उदते नमः।
नमस्ते प्राणप्राणते नमो अस्तु अपानते पराचि नामते नमः प्रतीचि नायते नमः सर्वस्मते इदं नमः इति प्राणायामस्य येऽपि भेदाः सन्ति येषु मन्त्रेषु सामान्येन अत्र निर्दिष्टाः सन्ति। वात आवात भेषजं विवात यद्रपः इत्यादि भावनाभिः यदि वयं प्राणायामान् कुर्मः तर्हि शरीरस्य सर्वेपि दोषाः निर्गच्छन्ति। अत्र नास्ति कश्चित् सन्देशः। सैन्यरूपाः प्राणाः इन्द्रम् आत्मानं सततं पापेभ्यः दुर्भावेभ्यः रक्षन्ति। वृत्रस्यत्वा श्वसथात् ईशमाण विश्वदेवा अजूहुवे मरुद्भिरिन्द्रते सख्यम् अस्मत्थेवमा विश्वः प्रीतना सखायः जयासि इत्यादिभिर्मन्त्रै प्राणायाम साधनादिभिः आत्मनः येऽपि प्रतिद्वन्द्विनः येऽपि दुर्भावाः सन्ति पापभावनाः सन्ति तान् पापभावान् परेत्य स आत्मरूपम् आत्मानं साक्षीकर्तुं शक्नोति इति प्राणायामस्य अनेके लाभाः वर्णन्ते। अग्रेपि मया विभूत्यादिविषयेपि किञ्चित् विवेचितमस्ति। एवं वेदशास्त्रेषु सर्वः अपि योगविद्याः संक्षेपेण सुधृतः इत्यत्र नास्ति कश्चित् सन्देहः। योगविद्या अमृतविद्या वर्तते। अस्माकं वैदिकशिक्षापद्धतौ सर्वप्रथमम् आदौ शिक्षावसरे छात्रः उपासनापद्धत्या एव दीक्ष्यते स्म। गायत्रीमन्त्रस्य पूर्वम् उपासनापद्धतिरीतिं शिक्षयित्वा वयं शिक्षायाः प्रारम्भं कुर्मः स्म। अद्यत्वे यावत्पर्यन्तम् एषा उपासनापद्धति अध्यात्मविद्या योगविद्या वा अस्माकं विद्यालयेषु विश्वविद्यालयेषु नाङ्गीक्रियते तावत्पर्यन्तं वयं भारतस्य ज्ञानविज्ञानपरम्परां गौरवं रक्षितुं न शक्नुमः। अतः अध्यात्मविद्या नूनमेव योगविद्या अस्माभिः उपासनीया इति उक्त्वा अहं विरमामि। सर्वेभ्यो भवन्तः प्रणमामि। ओम्।